अद्य वर्तते अस्मत्समक्षं वार्तावल्यन्तर्वीक्षणसरण्यां समुपस्थिता चीनदेशवास्तव्या मूलतः अथ साम्प्रतं जवाहरलालनेहरूविश्वविद्यालयस्य संस्कृतसंस्थानतः स्नातकोत्तरोपाधिं समर्जितप्राया चाङ्ग येङ्गसेन् अर्थात् अञ्जलिः। नमस्ते, स्वागतमपि च ते। नमो नमः। कथं चीनदेशवास्तव्या तावत् स्निग्धमनाः संस्कृते अभवत्? तत्र के सिद्धाः अभवन् नाम सहायकाः प्रेरकाः संस्कृतावधारण सम्भाषणक्रमे? पूर्वम् अहं ग्वाङ्ग्डोङ्ग् यूनिवर्सिटी आफ् फॉरेन् स्टडीस् इत्यत्र हिन्दीभाषां पठामि स्म। तत्र यः पुस्तकालयः अस्ति तस्मिन् संस्कृतसम्बद्धानि पुस्तकानि अपि लभ्यन्ते। तर्हि मया 范语入门 इत्याख्यं पुस्तकं प्राप्तम्। एतस्मिन् पुस्तके नानासंस्कृतग्रन्थानाम् अंशानां समाहारो भवति। अतः एतत् पुस्तकं पठित्वा मदीयम् औत्सुक्यं जातं। तदनन्तरम् अत्र भारतवर्षम् आगत्य संस्कृतं पठितुम् आरब्धवती। प्रारम्भे तु अहं किमपि न जानामि स्म, परन्तु मम ये सहपाठिनः सन्ति ते अत्यन्तम् उपकारात्मकाः सन्ति। तेषु कश्चित् मां संस्कृतव्याकरणं पाठयति स्म, अपरः संस्कृतस्य शुद्धोच्चारणम् अध्यापयति स्म। अन्यश्च मह्यं स्वकीयं पुस्तकानि अपि दत्तवान्। तेभ्यः अहम् अतीव कृतज्ञं ज्ञापयामि। तदनन्तरम् अहं संस्कृतसंवादशालाम् अपि गतवती। एतदतिरिच्य आधुनिकसन्दर्भे संस्कृतस्य प्रयोगः कथं भवितुं शक्यते इति वार्तावलीकार्यक्रमेण साफल्येन प्रदर्शितम्। किम् उत्तरितुं शक्नोति भवती यत् संस्कृत मण्डारिन् भाषयोः का भाषा अधिका प्राचीना, नाम तत्र का भिन्नता वर्तते, का समानता वर्तते उभयोः भाषयोर्मध्ये? उदाहरणार्थं स्वौ च समौ षष्ठाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भस्ङसौ संयोसु इति 21 सुपः प्रत्ययाः सन्ति। तत्र षष्ठ्याम् एकवचने ङस् इति। परन्तु यदा वयं वदामः मम, तव, तस्य, रामस्य इत्येतेषु सर्वत्र ङस् इति न श्रूयते, यतोहि तत्र परिवर्तनानि जातानि। परन्तु चीनीभाषायां तादृशानि परिवर्तनानि न सन्ति। उदाहरणार्थं मम इत्युक्ते चीनीभाषायां वो त, तव नीत, तस्य थात, रामस्य लोमोत, सर्वत्र त इति श्रूयते। अञ्जलेः इत्यस्य चीनीभाषायां किम्? आञ्जिलित। ओ, त इति। अस्तु। परन्तु उभयोः भाषयोः साम्यमपि वर्तते। तयोः स्वराः सन्ति। संस्कृतभाषायाम् उदात्तः अनुदात्तः स्वरितश्च भवन्ति। मन्त्रीं भाषायाः 4 स्वराः सन्ति। यिङ्-फिङ्, याङ्-फिङ्, शाङ्-शङ्, छि-शङ्। यथा संस्कृते उदात्तानुदात्तस्वरिताः भवन्ति तथैव। अस्तु, तत्र 4 भवन्ति स्वराः। अस्तु, मण्डारिन् भाषा प्रयोक्तारः ये भवन्ति अथवा हिन्दीभाषा प्रयोक्तारः ये भवन्ति ते स्वदेशस्य इतिहासं तथा जानन्ति यथा तत्र उल्लिखितं वर्तते। परन्तु मण्डारिन् भाषा प्रयोक्त्री, चीनी भाषा प्रयोक्त्री संस्कृतज्ञानं समर्ज्य किं विशिष्टं भिन्नं रुचिकरं ज्ञातवती? तत्र चीनदेशे प्राचीनकालात् भारतीयबौद्धधर्मस्य प्रभावः प्रसिद्धः एव। चीनदेशतः फास्यन्, श्वेन्जाङ्ग्, अस्तु, उच्चारणवैविध्यमस्ति, यीजिन् इति प्रमुखाः। भारतदेशतः काश्यपमातङ्गः, कुमारजीवः, ज्ञानगुप्तः, बौद्धधर्मश्च प्रसिद्धतमः। तत्र दक्षिणभारततः बौद्धधर्मः इत्याख्यः धर्मप्रसारकः आसीत्।
सः चीनदेशस्य शाओलिन् टेम्पल् इत्यत्र निवसति स्म। तत्र त्याः ये शिष्याः सन्ति ते किञ्चित् निर्बलाः आसन्। एवं शारीरिकदृष्ट्या अस्तु। तर्हि तेषां शरीराणां दृढीकरणार्थं बौद्धधर्मः व्यायामेन अकरोत्। अस्तु। तर्हि तेन एव शाओलिन् कुङ्फु इत्यस्य आधारः स्थापितः। भारतस्य अपरं नाम तत्र चीनदेशस्य इतिहासे किं वर्तते? भारतम् इति वदन्ति जनाः अथवा किमपि अन्यत् नाम? उपलभ्यमानानां ग्रन्थानाम् आधारेण अस्माभिः ज्ञायते यत् भारतस्य बहूनि नामानि आसन् चीनीभाषायां, यथा शन्तु, स्यन्तौ, थियञ्चु, च्वेन्दु इत्यादीनि। इन्दु इति। इन्दु अथ चन्द्रमा। अस्तु। चीनदेशे नाम संस्कृताध्ययनाध्यापनस्य स्थितिः कीदृशी वर्तते? तत्र बहवः छात्राः न सन्ति, परन्तु संस्कृतं प्रति जनानाम् अभिरुचिः वर्तेतरं। तत्र एकस्मिन्नेव विश्वविद्यालये अर्थात् पेकिङ्ग् यूनिवर्सिटी इत्यत्र संस्कृतसम्बद्धाः स्नातकादिकार्यक्रमाः विद्यमानाः सन्ति। तदनन्तरं केषुचित् विश्वविद्यालयेषु संस्कृतं वैकल्पिकविषयरूपेण पाठ्यते, यथा फुटान् यूनिवर्सिटी, शेञ्जन् यूनिवर्सिटी, जजियाङ्ग् यूनिवर्सिटी इत्यादयः। तत्र तिब्बते सङ्ग्रहालयः वर्तते विशिष्टः कश्चन पाण्डुलिपीनां। तत्र पाण्डुलिपीनां नाम अद्वितीयानां पाण्डुलिपीनां साहाय्यं स्वीकृत्य संस्कृतं कथम् उपकर्तुं शक्यते? तत्र तिब्बत् मध्ये वस्तुतः ये धर्मसङ्ग्रहालयाः सन्ति तेषु प्रायशः 60,000-प्यधिकानि संस्कृतपाण्डुलिपीनां पृष्ठानि सन्ति। वस्तुतः चीनदेशे समीचीनाः विद्वांसः सन्ति, यथा तत्र पेकिङ्ग् यूनिवर्सिटी इत्यतः ये शाओयोङ्ग् इत्याख्यः विद्वान् अस्ति। स चीनीभाषामपि जानाति, संस्कृतभाषामपि जानाति, तिबेथन् भाषामपि जानाति। तर्हि तेन मूलमध्यमकारिका इत्याख्यः तत्र तिब्बतः प्राप्तः ग्रन्थः सम्पादितः भाषात्रये। तर्हि मन्ये यदि अहं भाषात्रयं जानामि तर्हि गमिष्यामि। अन्तिमः प्रश्नः मम, यत् तादृशीं संस्कृतोक्तिं स्मरति भवती यत्र अथवा यस्याः उक्तेः मण्डारिन् भाषायां चीनी भाषायामपि तत्र समानम् अर्थं वयं कथयितुं शक्नुमः, यत् यथा सुभाषितं भवति तथैव मण्डारिन् भाषायां तत्र समानः अर्थः तस्य वचनस्य, तथा किमपि स्मरति? यथा श्लोकः वर्तते तर्हि गेयः। तत्र संस्कृतसुभाषितम् एकं वर्तते। आयुषक्षण एकोऽपि सर्वरत्नैर्न लभ्यते, नीयते स वृथा येन प्रमादस्सु महानहो। तत्र माण्ड्रिन् भाषायाम् अपि एका उक्तिः वर्तते, यी च्वन् ग्वाङ्यिन् यी च्वन् जिन् च्वन् जिन् नाम्मै च्वन् ग्वाङ्यिन्। प्रतिपदम् अर्थं बोधयतु अस्मान्। अत्र ग्वाङ्यिन् नाम क्षणः। एवं क्षणः वा? जिन् नाम स्वर्णम्। अस्तु। तर्हि तस्य अर्थः अस्माकं प्रत्येकं क्षणं स्वर्णम् इव मूल्यवान् अस्ति, परन्तु स्वर्णैः व्यतीतः कालः पुनः न प्राप्यते। अस्तु, बहु सम्यक्, बहु सम्यक्, शोभनम्। एवमेव शुद्धं मनोहरं मिष्टं च संस्कृतं सम्भाष्य सर्वान् भारतीयान् अभिप्रेरयतु, इतोपि सकलान् वैदेशिकान् प्रेरयतु इति शुभतामातनोमि अहं त्वदर्थं। नमो नमः। धन्यवादः।